तत्सत् श्री श्री गीता महात्मा ओम नमो भगवते वासुदेवाय। ऋषि उवाच गीतार्चैव महात्मां यथावत् सुतमेवाद पुरा नारायणक्षेत्रे वैश्येन मुनिनोदितम्। श्रुत उवाच भद्रं भगवता पिष्ठं यद्धि गुप्ततमं परं शक्यते केन तदुक्तं गीता महात्म्यम् उत्तमम्। कृष्ण जानति वै सम्यक् किञ्चित् कुन्तीसुता फलं वैश्यो वा वैश्यपुत्र वा यज्ञवल्क्यः मैथिलाः। अन्ये श्रवणश्रुत्वा लेशं संकीर्तयन्ति च तस्माद् किञ्चित् वदाम्यत्र वैशशासनमया श्रुतम्। सर्वोपनिषद गाव दुग्धा गोपालनन्दना पार्थवत्स सुधीर्भुक्ता दुग्धं गीतामृतं महत्। सारथ्यम् अर्जुनस्यादौ कुर्वन् गीतामृतं ददौ लोकोत्तराय उपकाराय तस्मै कृष्णात्मने नमः। संसारसागरं घोरं तर्तुमिच्छति य नरः गीतानावं समासद्य पारं यति सुखेन सा। गीताज्ञानं श्रुतं नैव सदैव अभ्यासय गताः मोक्षमिच्छति मूढात्मा याति बालकहस्यतम्। ये शृण्वन्ति पठन्त्येव गीतशास्त्रम् अहर्निशं न ते वै मानुषाज्ञेया देवरूपान् संशयाः। गीताज्ञानेन सम्बद्धं कृष्ण प्रहर्जुनाय वै भक्तितत्त्वं परं तत्र सगुणं वाथ निर्गुणम्। सोपनष्टदशैरेवं भक्तिमुक्तिसमुश्रितयः क्रमश चित्तशुद्धिः स्यात् प्रेमभक्त्यादिकर्माणि। साधुर्गीतमभ्यसिष्यानं संसारमालनाशनं श्रद्धाहीनस्य तत्कार्यं कुस्तिस्नानं वृथैव तत्। गीतायाश्च न जानति पठनं नैव पाठनं स एव मनुष्ये लोके मोघकर्म करो भवेत्। तस्माद् गीतं न जानति नाधमस्तत्परजनाः धीकतस्य मनुषं देहं विज्ञानं कुलशीलतम्। गीतार्थं न विजानाति नाधमस्तत्परजनाः धीक शरीरं शुभं शीलं विभावं तद्गृहाश्रमम्। गीताशास्त्रं न जानति नाधमस्तत्परजनाः धीक प्रारब्धं प्रतिष्ठां च पूजां मानं महत्तमम्। गीताशास्त्रे मतिर्नास्ति सर्वं तन्निष्फलं जगः धीक तस्य ज्ञानदातरं व्रतं निष्ठं तपो यशः। गीतार्थो पठनं नास्ति नाधमस्तत्परजनाः गीता गीतं न यज्ज्ञानं तद्विद्यासुरसम्मतम्। तन्मघं धर्मरोहितं वेदवेदान्तगर्हितं तस्माद् धर्ममयी गीता सर्वज्ञानप्रयोजिका। सर्वशास्त्रसारभूता विशुद्ध्या सा विशिष्यते। योधीते विष्णुपरबाहे गीतां श्रीहरिवासरे स्वापन् जाग्रन् चलं तिष्ठन् शत्रुर्भिन्नस्रह्यते। शालग्रामशिलायां वा देवागारे शिवालये तीर्थे नद्यात् पठेद् गीतं सौभाग्यं लभते ध्रुवम्। देवकी नन्दन कृष्ण गीतपाठेन तुष्यति यथा न विधिर्दानेन यज्ञतीर्थव्रतादिभिः। गीताधीता च येनापि भक्तिभावेन चेतसा वेदशास्त्रपुराणादि तेनाधीतानि सर्वशः। यज्ञस्थाने सिद्धपीठे शिलाग्रे सत्सभासु च यज्ञे च विष्णुभक्ताग्रे पठन् सिद्धिं परं लभेत्। गीतापाठं च श्रवणं यः करोति दिने दिने कृतववाजिमेधद्याः कृतस्तेन सदक्षिणाः। यः शृणोति च गीतार्थं कीर्तयत्येव या परं श्रोवयश्च परार्थं वै स प्रयाति परं पदम्।
गीतया पुस्तकं शुद्ध्यं यर्पयेत्येव सादरात् विधिना भक्तिभावेन तस्य भर्या प्रिया भवेत्। यशो सौभाग्यम् आरोग्यं लभते नत्र संशयाः द्वैतानां प्रियो भूत्वा परमं सुखम् उष्णुते। अभिचारोद्भवं दुःखं वर्षापो आगतं च यत् नोपसर्पति तत्रैव यत्र गीतार्चनं गृहे। तापत्रयोद्भवा पीडा नैव व्याधिर्भवेत् क्वचित् न शापो नैव पापं च दुर्गतिर्नरकं न च। विस्फोटकादाय देहे न बाधन्ते कदाचनाः लभेत कृष्णपादे दास्यां भक्तिं च अव्यभिचारिणीम्। जायते सततं सख्यं सर्वजीवगणैः सह प्रारब्धं भुञ्जते वापि गीता अभ्यासारतस्य च स मुक्तः स सुखी लोके कर्मणा न फलिप्यते। महापापातिपापानि गीताध्यायी करोति चेत् न किञ्चित् स्पृश्यते तस्य नौलिनीदलम् अम्भ्यसा। अनाचारोद्भवं पापम् अवच्यादि कृतं च यत् अभक्ष्यभक्षजं दोषम् अस्पर्शस्पर्शजं तथा। ज्ञानाज्ञानं कृतं नित्यम् इन्द्रियैर्जनितं च यत् तत्सर्वं नाशमयाति गीतापाठेन तत्क्षणात्। सर्वत्र प्रतिभूत्या च प्रतिगृहे च सर्वशः गीतापाठं प्रकुर्वान् न लिप्यते कदाचन। रत्नपूर्णं महि सर्वं प्रतिगृहाभिधानतः गीतापाठेन चैकेन शुद्धस्फटिकवत् सदा। यस्यन्तः कारणं नित्यं गीतायां रमते सदा स शग्निक सदा जापि क्रियावान् स च पंडिता। दर्शनीय स धनवान् स योगी ज्ञानवानपि स एव यज्ञिको याजी सर्ववेदार्थदर्शकाः। गीताया पुस्तकं यत्र नित्यपाठश्च वर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि भूतले। निवसन्ति सदा देहे देहे शेष अपि सर्वदा सर्वे देवस्य ऋषय यज्ञिन देहरक्षकाः। गोपाल बालकृष्णापि नारद ध्रुव पार्षदयः सहाय जायते शीघ्रं यत्र गीता प्रवर्तते। यत्र गीता विचारश्च पठनं पाठनं तथा मोदते तत्र श्रीकृष्ण भगवन् राधाया सह। भगवन् श्रीकृष्णयुवाच गीता मे हृदयं पार्थ गीता मे सारोत्तमं गीता मे ज्ञानमुत्तग्रं गीता मे ज्ञानमव्ययम् गीता मे चोत्तमं स्थानं गीता मे परमं पदं गीता मे परमं गृहं गीता मे परमो गुरुः। गीताश्रयेऽहं तिष्ठामि गीता मे परमं गृहं गीता ज्ञानं समाश्रित्य त्रिलोकीं पालयाम्यहम्। गीता मे परम विद्या ब्रह्मरूपा न संशया अर्धमात्र हरा नित्यम् अनिर्वच्य पदात्मिका। गीता नमानि वक्ष्यामि गुह्यानि शृणु पाण्डव कीर्तनात् सर्व पापानि विलयं यन्ति तत्क्षणात्। गंगा गीता च सावित्री सीता सत्या पतिव्रता ब्रह्मावली ब्रह्म विद्या त्रिसंध्या मुक्तिगेहिनी अर्धमात्रा चिदानंद भवग्नि भ्रांति नाशिनी वेदत्रयी परानंद तत्त्वार्थ ज्ञान मंजरी। इत्येतानि जपे नित्यं नरो निश्चल मानसः ज्ञान सिद्धिं लभेन् नित्यं तथान्ते परम पदम्। पाठ्य समर्थः संपूर्णं तदर्ध पाठमाचरेत् त्वदा गोदानजं पुण्यं लभते नत्र संशयः। त्रिभागं पाठमानस्तु सोमयागफलं लभेत् षडंशं जपमानस्तु गङ्गास्नानफलं लभेत्। तथाध्यायद्वयं नित्यं पठमानो निरन्तरं
इंद्रो लोकम अवप्नोति कल्पमेकं वसेत् ध्रुवम्। एकमध्यायकं नित्यं पठोति भक्तिसंयुतः रुद्रलोकम् अवप्नोति गणभूत्या वसेस्वरम्। अध्यायार्धं च पादं वा नित्यं या पठेत जनाः प्राप्नोति रोबिलकं स मन्वन्तर समाशतम्। गीताया श्लोकदशकं सप्तपञ्चचतुष्टयं त्रिद्येकमेकमर्धं वा श्लोकानां या पठेन्नराः चन्द्रलोकम् अवप्नोति वर्षनामयुतं तथा। गीतार्थम् एकं पादं च श्लोकम् अध्यायमेव च स्मरं त्यक्ता जनो देहं प्रयाति परमं पदम्। गीतार्थम् ओपि पाठं वा शृणुयादन्तकालतः महापातकयुक्तयोऽपि मुक्तिभागी भवेज्जनाः। गीता पुस्तको संयुक्ताः प्राणस्त्यक्ता प्रयाति या वैकुण्ठं समवाप्नोति विष्णुना सह मोदते। गीताध्याय समायुक्तो मृतमानुषं व्रजेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमम्। गीतेत्युच्चार संयुक्तो म्रियमाणो गतिं लभेत् यद् यत् कर्म च सर्वत्र गीता पाठो प्रकृतिमत् तत्तत् कर्म च निर्दशं भूत्या पूर्णत्वमप्नुयात्। पितॄनुद्दिश्य या श्रद्धे गीतापाठं करोति हि सन्तुष्टा पितरस्तस्य निरयादयन्ति सर्गतिम्। गीतापाठेन सन्तुष्टः पितरः श्रद्धतर्पिताः पितृलोकं प्रयान्त्येव पुत्राशीर्वाद तत्पराः। गीतापुस्तकदानं च धेनुपुच्छसमन्वितं कृत्वा च तद्दिने सम्यक् गीतार्थ जायते जना। पुस्तकं हेम संयुक्तं गीतया प्रकरोति यः दत्त्वा विप्राय विदुषे जायते न पुनर्भवम्। शतपुस्तकदानं च गीतया प्रकरोति यः स याति ब्रह्मसाधनं पुनरावृत्ति दुर्लभम्। गीतादान प्रभावेन सप्तकल्पमितः समाः विष्णुलोकम् अवाप्यन्ते विष्णुना सह मोदते। सम्यक् श्रुत्या च गीतार्थं पुस्तकं या प्रदापयेत् तस्मै प्रीत श्रीभगवन् ददाति मानसप्सितम्। देहं मनुष्यमाश्रित्य चतुर्वर्णेषु भारत न शृणोति न पठति गीताम् अमृतरूपिणीम्। हस्तात् उक्तामृतं प्राप्तं स नरो विषमश्नुते। जनः संसार दुःखार्तो गीताज्ञानं समालभेत् पीत्वा गीतामृतं लोके लब्धा भुक्तिं सुखी भवेत्। गीतामाश्रित्य बहवः भूभुजो जनकादायः निर्धूतकल्मषलोके गतस्ते परमं पदम्। गीताशूना विशेषोऽस्ति जनेषुच्चारकेषु च ज्ञानस्यैव समग्रेषु समाब्रह्मस्वरूपिणी। यभिमानेन गर्वेण गीतानिन्दं करोति च समेति नरकं घोरं यावदाहूत संप्लवम्। अहङ्कारेण मूढात्मा गीतार्थं नैव मन्यते कुम्भिपाकेषु पच्येत यावत् कल्पक्षयो भवेत्। गीतार्थं वाच्यमानं य न शृणोति समीपतः स शुकरभवं यनिम् अनेकामधिगच्छति। चौर्यं कीर्त्यां च गीतया पुस्तकं या समानयेत् न तस्य फलं किञ्चित् पठन् च वृथा भवेत्। य श्रुत्य नैव गीतार्थं मोदते परमार्थतः नैव तस्य फलं लोके प्रमतस्य यथाश्रमाः। गीतं श्रुत्वा हिरण्यं च भज्यं पट्टम्बरं तथा निवेदयेत् प्रदानार्थं पीतये परमात्मनः। वाचकं पूजयद्भक्त्या द्रव्यवस्त्रादि उपस्करायः अनेकैर्बहुधा प्रीत्या तुष्यतं भगवान् हरि। सूतो उवाच
महात्म्यम् एतद् गीतया कृष्णप्रक्तं पुरातनं गीतान्ते पठते यस्तु यथोक्तो फलभाग भवेत्। गीतया पठनं कृत्वा महात्म्यं नैव या पठेत् वृथा पाठफलं तस्या श्रम एव उदाहृताः। एतन्महात्मा संयुक्तं गीतापाठं करोति यः श्रद्धया या शृणोत्येव परमां गतिमाप्नुयात्। श्रुत्वा गीतामर्थयुक्तं महात्म्यं या शृणोति च तस्य पुण्यफलं लोके भवेत् सर्वसुखावहम्। इति श्री वैष्णवीय तंत्रसारे श्रीमद्भगवद्गीता महात्म्यं समाप्तम्।